ओम श्री गणेशाय नमः। ओम देवी ब्रह्मचारिण्यै नमः। दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहम्। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहम्। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहम्। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां
धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी
धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी। शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी। अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ। पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी। षोडशी सदा पातु नभो गृहो च पादयो। अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधानाकरपदमाभ्यां मक्षमालाकमण्डलो। देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां। धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां। पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां। कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी। ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी। धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी। शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी। अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ। पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी। षोडशी सदा पातु नभो गृहो च पादयो। अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। दधानाकरपदमाभ्यां मक्षमालाकमण्डलो। देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां। जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां। गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां। धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां। पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां। कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। तपश्चारिणी त्वं हि तापत्रयनिवारिणी। ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी। धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी। शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं। त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी। अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ। पञ्चदशे कण्ठं पातु
मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां
गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं
नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ
पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां
ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं
चारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्म चारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्म चारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्म चारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्म चारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्म चारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्म चारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्म चारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्म चारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ
पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्मचारिणीं प्रणमाम्यहं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पंचदशे कंठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अंगप्रत्यंगं सततं पातु ब्रह्मचारिणी दधानाकरपदमाभ्यां मक्ष्यमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां
ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्म चारिणीं प्रणमाम्यहम् नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां ब्रह्म चारिणीं प्रणमाम्यहम् शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां ब्रह्म चारिणीं प्रणमाम्यहम् त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अर्पणा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशे कण्ठं पातु मध्यदेशं पातु महेश्वरी षोडशी सदा पातु नभो गृहो च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी।